ಕನ್ನಡದ ಸಾಂಸ್ಕೃತಿಕ ಚಾನಲ್ ಗುರುವೀರ ಕನ್ನಡ ಬ್ಲಾಗ್. ಅಮೃತ ಸಂಜೀವನ ಧನ್ವಂತರಿ ಸ್ತೋತ್ರಂ ಪೂರ್ವಪೀಠಿಕಾ. अथाबलमहं वक्ष्येऽमृतसञ्जीवनं स्तवं यस्यानुष्ठानमात्रेण मृत्युर्दूरात् पलायते। असाध्याः कष्टसाध्याश्च महारोगा भयङ्कराः शीघ्रं नश्यन्ति पठनादस्यायुश्च प्रवर्धते। शाकिनी डाकिनी दोषाः कुदृष्टिग्रह शत्रुजाः प्रेतभेतालयक्षोत्तता बाधा नश्यन्ति चाखिला। दुरितानि समस्तानि नानाजन्मोद्भवानि च संसर्गज विकाराणि विनियन्तेऽस्य पाठतः। सर्वोपद्रवनाशाय सर्वबाधा प्रशान्तये आयुः प्रवर्धये चैतत्स्तोत्रं पठमद्भुतम्। बालग्रहाभिभूतानां बालानां सुखदायकं सर्वारिष्टहरं चैतद्फलपुष्टिकरं परं। बालानां जीवनायैतत्स्तोत्रं दिव्यं सुधोपमं मृत्युवत्सत्वहरणं चिरं जीवित्वकारकं महारोगाभिभूतानां भयव्याकुलितात्मनां सर्वाधिव्याधिहरणं भयग्नममृत्योपमम्। अल्पमृत्युश्चापमृत्युः पाठादस्य प्रणश्यति। जलाग्नि विषशस्त्रादि न हि शृङ्गिभयं तथा। गर्भरक्षाकरं स्त्रीणां बालानां जीवनप्रदं महारोगाहरं नृणामल्पमृत्युहरं पदं। बालारुदाश्च धरुणा नरानार्यश्च दुःखिताः भवन्ति सुखिनः पाठादस्य लोके चिरायुषः। बालारुद्धाश्च धरुणा नरा नार्यश्च दुःखिताः भवन्ति सुखिनः पाठादस्य लोके चिरायुषः। अस्मात् परं तरं नास्ति जीवनोपायके हि कः। तस्मात् सर्वप्रयत्नेन पाठमस्य समाचरेत्। मयुतार्थिकं वाच सहस्रार्थिकं तदा वदर्थं वा तदर्थं वा पठेदेतच्च भक्तितः। कलशे विष्णुमाराध्य दीपं प्रज्वाल्य यत्नतः सायं प्रातश्च विधिवत् स्तोत्रमेतत् पठेत् सुधी। सपिशा हविषा वाभि सम्यागेनाथ भक्तितः दशांशमानदो होमं कुर्यात् सर्वार्थसिद्धये। धन्वन्तरि स्तोत्रम्। नमो नमो विश्वविभावनाय नमो नमो लोकसुखप्रदाय नमो नमो विश्वसृजीश्वराय नमो नमो मुक्तिवरप्रदाय। नमो नमस्तेऽखिललोकपाय नमो नमस्तेऽखिलकामदाय। नमो नमस्तेऽखिलकारणाय। नमो नमस्तेऽखिलरक्षकाय। मुदा संसिच्चामृषकर्ह महारिष्टं चिरं जीवय। स्त्रीरूपं वरभूषणाम्भरधरं त्रैलोक्यसम्मोहनं कृत्वा पायति स्म यः सुरगणान् पीयूष मृत्युत्तमं चक्रे दैत्यगणान् सुधाविरहितान् सम्मोदसत्त्वं मुदा संसिच्चामृषकर्ह महारिष्टं चिरं जीवय। चाक्षुषो दधि सम्प्लाव भुवेदपजशुरा कृते सिंचामृतगणश्चिरं जीवय जीवय। पृष्ठमन्दरनिघूर्णनिद्राक्षकमठाकृते सिंचामृतगणश्चिरं जीवय जीवय। यां छालबलित्रासमुक्तनिर्जरवामन सिंचामृतकणश्चिरं जीवय जीवय। धरोद्धार हिरण्याक्षघात क्रोडाकृते प्रभो सिंचामृतकणश्चिरं जीवय जीवय। भक्तत्रास विनाशात् चण्डत्व नरहरे विभो सिंचामृतकणश्चिरं जीवय जीवय। क्षत्रियारण्य संच्छेदकुटारकररेणुक सिंचामृतकणश्चिरं जीवय जीवय। रक्षोराज प्रतापाब्धि शोषणाशुगराघव सिंचामृतकणश्चिरं जीवय जीवय। भूभारासुरसन्दोहकालाग्ने रुक्मिणीपते सिंचामृतकणश्चिरं जीवय जीवय। वेदमार्ग रतानर् विभ्रान्तर्बुद्धरूपदृक् सिंचामृतकणश्चिरं जीवय जीवय। कलिवर्णाश्रमास्पष्टधर्मत्रयी कल्कीरूपभ्राक् सिंचामृतकणश्चिरं जीवय जीवय। असाध्याः कष्टसाध्या ये महारोगा भयङ्कराः छिन्दितानाश्वचक्रेण चिरं जीवय जीवय। अल्पमृत्युं चापमृत्युं महोत्पादानुपद्रवान् भिन्दि भिन्दि गदाघातैश्चिरं जीवय जीवय। अहं न जाने किमपि त्वदन्यात् समाश्रयेनाथ पदाम्बुजते कुरुष्व तद्धन्मनसीप्सितं ते सुकर्मणा केन समक्षमेयाम्। त्वमेव तातो जननि त्वमेव त्वमेव नाथश्च त्वमेव बन्धुः विद्याधनागारकुलं त्वमेव त्वमेव सर्वं मम देवदेवः। न मेऽपराधं प्रविलोकलप्रभोपराध सिन्धोश्च दयानिधिस्त्वं तातेन दुष्टोऽपि सुतः सुरक्षते दयालुता तेव तु सर्वदास्मान्। अहह विस्मरणात् न मां सदा करुणया निजया परिपूरितः भुवि भवान् यदि मे न हि रक्षकः कथमहो मम जीवनमत्र वै। दह दह कृपया त्वं व्याधिजालं विशालं हर हर करवालं चाल्पमृत्यो करालं निजजनपरिपालं त्वां भजे भावयालं कुरु कुरु बहुकालं जीवितमे सति सुधमाता पितृसदालम्। अयत्र धर्माचरणं न जानं मृतं मया को न च विष्णुचर्चा न पितृकोऽपि रमरामरार्चा स्वल्पाश्वस्तत्र जना भवन्ति। मंत्र। क्लीं श्रीं क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय नाशय। क्षरौं आरोग्यं कुरु कुरु। ह्रीं दीर्घमायुर्देहि देहि स्वाहा। फलश्रुति। अस्य धारणतो जापादल्पमृत्युः प्रशाम्यति। गर्भरक्षाकरं स्त्रीणां बालानां जीवनं परं। 150 शक्त्याथ वा पञ्चाधिशंतिं। पुस्तकानां गृहेभ्यस्तु दध्यादीर्घायुष्याप्तये। भूर्जपत्रे विलिखेद्यं कण्ठे वा बाहुमूलके सन्धारयेद्गर्भरक्षा बालरक्षा प्रजायते। सर्वे रोगा विनश्यन्ति सर्वबाधा प्रशाम्यति। कुदृष्टिजं भयं नश्येत तथा प्रेतादिजं भयं। मया कथितमेतत्ते अमृतसञ्जीवनं परम् अल्पमृत्युहरं स्तोत्रं मृतवत्सत्त्वनाशनम् इति सुदर्शनसंयुतोक्त अमृतसञ्जीवनं धन्वन्तरिस्तोत्रम्। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। ಈ ಚಾನಲ್ಗೆ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಲೈಕ್ ಕೊಡಿ, ಶೇರ್ ಮಾಡಿ ಮತ್ತು ಐಕಾನ್ ಬೆಲ್ಲನ್ನು ಕ್ಲಿಕ್ ಮಾಡಿ. ಧನ್ಯವಾದಗಳು.